Chapter 1, Sloka 33. येषा मर्ते काङ्क्षितन्नः येषा मर्ते काङ्क्षितन्नः येषा मर्ते काङ्क्षितन्नः राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च येषा मर्ते काङ्क्षितन्नः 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 राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे त इमेव स्थिता युद्धे त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च प्राणान् त्यक्त्वा धनानि च प्राणान् त्यक्त्वा धनानि च त इमेव स्थिता युद्धे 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 प्राणान् त्यक्त्वा धनानि च येषा मर्ते काङ्क्षितन्नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.